न्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधीभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैषैरनभ्यर्थितानभि अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकबलपारिजातो हरे त्वं क्षुद्रं तं शक्रवाडी द्रुममभिलषति व्यर्थम् अर्थिव्रजोऽयं सूर्यस्पर्धिकिरीटमूर्ततिलकत् प्रोद्वासि फालान्धरं कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुडं दण्डोदन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रुवं वनमाल्यकारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्गारि पङ्केरुकां काञ्चित् काञ्चन काञ्चलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदा मूर्तिं तव आर्तिच्छदम् परन्दो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते परतकथयन्तो गुणगताः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरुचरणयुक्मन्त्ररसं भवक्षेत्रप्राप्तो कर्मभिजते पूजनविधौ पवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते दशकम् 5 विराळ् पुरुषोल्पत्ति व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयं नो मृत्युश्च तदामृतं च समभूत्ना नो न रात्रे स्थितिः तत्रैकस्त्वं मश्यदा किल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिमका विश्वं च कार्यं विभो चिल्लीलारदिमेयुषि त्वयि तदा निर्लीनता माययुः तेषां नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठदा नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपारर्थकलविगता वीक्षां सुशिक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिल दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधो तस्या सहायक्रियां माया सन्निहितो प्रविष्ट बभुषा साक्षी दिगीतो भवान् भेदैस्तां प्रतिबिम्बदो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता भगवता संजोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहिमत्यद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधक महन्दत्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोदि बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणाक्रमात् त्रिविधतां दासाद्य वैकारिको भूयस्तैजसदामसौ इति भवान् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्वश्विनो वह्नीन्द्राच्युतमित्रगान् विदुविधि श्रीरुद्रशारीरिकान् भूमन्मानसबुद्ध्यहं कृतिमिल चित्ताख्यव्यवृत्त्यन्विदं तच्चान्दकरणं विबोधबलात् सत्त्वांश एवास्मृतत् जातस्तैजसदो दशेन्द्रियगणतत्तामसंशात् पुनः तन्मात्रं नभसो मरुत्पुरपदे शब्दाजनि त्वद्बलात् शब्दाद्योऽव्यम तदससर्जित विभो स्पर्शं तदो मारुदं तस्माद्रूपमतो महोदचरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्याद्यदन्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशमयस्तामसात् एते भूतगणास्तदेन्द्रियगणाका देवाश्च दादा पृथक् नोषे कुर्भुवनाण्ड निर्मितिविधौ देवैरभिस्तदा त्वं नानाविधसूक्तिभिर्नुदगण तत्त्वान्यमुन्याविशन् चेष्टाशक्तिमुदीर्यतानि कडयन् हैरण्यमण्डं व्यदा अण्डं तत्खलु पूर्वससृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्नन्न कृताश्च दुर्दश जगद्रूपं विराडा स्वयं सहस्रैकरपादमूर्धनिभकै निःशेषजीवात्मगो निर्बाधोऽसि मरुत्पुरादिवसमां त्रायस्व सर्वामया दशकम् 6 विराट् स्वरूपवर्णनम् एवं च दुर्दश जगन्मयतां गदस्य पादाळमीश तव पादतलं वदन्ति पादोद्वयद्देशमभिदेवरसातलं ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमधोसुतलं च जानु कीरोजुभङ्गयुगलं विरतालदे द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुख
च जनस्तपस्तु फालं शिरस्तव नमस्तमयस्य सत्यम् एवं जगन्मयदया जगदाद्रितैरपि अन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकान्त छन्दांसि केशभगनास्तव केशपाशाख उल्लासे चिल्लियुगलं द्रुहिणस्य गेकं पक्ष्माणि रात्रिदिवसौ सविदा च नेत्रे निःशेष विश्वरजना च कटाक्षमोक्षका कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभत्रवे च भगवन्नदरोदरौष्टौ तारागणाश्च शवनश्च दंष्ट्रा मायाविलाससहितं श्वसितं समीरो जिह्वा जलं वजमनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमाग्निः देवाबुजास्तनयुगं तव धर्मदेवः पृष्ठं स्वधर्म इह देव मनः सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिसमुद्रनिभगावसनं तु सन्ध्ये शेफप्रजापतिरन्सौ वृषणौ च मित्रः शोणीस्थलं मृगगणापदयोर्नखास्ते कृत्युष्ट्रदैन्दवमुखागमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारूरुयुग्मचरणं करुणाबुदेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाक नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मयवपस्तु कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वादालयादिव नमोऽस्तु निरुन्दिरोगान्. Thank you.